या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करः प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा शुक्लां ब्रह्मविचारसार परमामाद्याय जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां चाद्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिः प्रदां शारदाम्। वागर्थाविव सम्पृक्तौ वागर्थः प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। सर्वेषां स्वागतं करोमि। गतवर्गे वयं 30तमः तथा 31तमः श्लोकयोः अध्ययनं कृतवन्तः। अहं स्क्रीन् शेर् करोमि। अहम् इदानीं किमपि न वदामि, भवन्तः एव तस्य व्याख्यां कुर्वन्तु। ये श्लोकाः अस्माभिः पूर्वम् अधीताः दृश्यते? दृश्यते खलु? आं महोदय। नमस्ते महोदय। नमस्ते, दृश्यते स्वागतम्। महोदय। यथा मया उक्तं 30तमः श्लोकः का बोधयति वा का बोधयति इदानीं? कृष्णप्रिया भगिनी, भवती प्रयत्नं करोति वा? नमस्ते महोदय। नमस्ते, आं स्वागतम्। महोदय, प्रयत्नं करोमि। सवेलावप्रवलयां परिखीकृतसागराम् अनन्यशासनामूर्वीं शशासैकपुरीमिव। इदानीं व्याख्यां करोतु, यथा अस्माभिः पूर्वतनवर्गे दृष्टवन्तः दृष्टः। पदच्छेदः अपि न, केवलं वाक्यं करोतु। वाक्यम्, ओके। सः वेलावप्रलयाम् अत्र दिलीपः परिकीर् चिन्ता मास्तु, प्रयत्नं करोतु, चिन्ता मास्तु। तस्य पुरं आदौ किं करणीयं पश्यतु। इदानीं त्रीणि विशेषणानि इदानीं त्यजतु। सः शशास, अन्वयं कथं करणीयं? प्रथम तिङन्तं किम् अस्ति इति चिन्तयतु। अत्र शशास इति तिङन्तपदं, क्रियापदं। केवलं व्याख्या करणीया। सः दिलीपः पूर्वीं एकपुरीम् इव सः दिलीपः पुरीं पूर्वीम् इत्युक्ते पृथिवीं अस्ति खलु। पूर्वीं एकपुरीमिव शशास।
एकपुरीमिव शशास. So Dilipa ruled the entire world Entire like a world single city. city. Now, Kidrishim Urvim Sa Sashasa त्रीणि परिकृतसागर. विशेषणानि कविना प्रयुक्तानि अत्र. एकं वेलावप्रबलयां, द्वितीया परिखी कृतसागरं, तृतीयम् अनन्यशासनाम्. किञ्चित् अन्तर्जाल समस्या वर्तते. आशुतोष महोदय, भवान् प्रयत्नं करोति वा? अन्म्यूट् भवतु आदौ. दिलीपस्य राज्यस्य I know Seema is Siman, but Seemayaः इंगितं करोति आदौ. इंगितं करोति तस्य आरती महोदय, एकनिमिषं म्यूट् भवतु. आशुतोष महोदय, भवान् वदतु इदानीं. तस्य राज्यस्य सः दिलीपः पूर्वीं शशास. सः दिलीपः पूर्वीं शशास. एकपुरीम् इव शशास. कीदृशीं किमिव शशास? एकपुरीमिव शशास. इदानीं कीदृशीं पूर्वीं सः शशास? वेलावप्रबलयाम् उर्वीं शशास. परिखीकृतसागराम् उर्वीं शशास. अनन्यशासनाम् उर्वीं शशास. इदानीं वेला इत्युक्ते समुद्रतटानि, समुद्रतटाः वा तटानि. समुद्रतटाः एव वप्र तस्याः सा ताम्. वलयाकारेण वर्तुलाकारेण एव वप्रः भवति खलु. यथा रैम्पार्ट् आङ्ग्लभाषायां वदामः, वाल्, भित्तिः. समुद्रतटाः एव सर्वतः तस्य राज्यस्य रक्षणं करोति. वेला वप्रवलयां, वलयां वर्तुलाकारेण सर्वतः तस्य रक्षणं करोति. सागराः परिखीकृतं सागराम् इत्युक्ते सागराः स्वयमेव यदा परिखीकृताः आसन् तादृशीम् उर्वीं स शशास. पुनः अनन्यशासनाम्. दिलीपेन सदृशी अन्य कोऽपि शासकः अपि नासीत्. तादृशीम् उर्वीं दिलीपः शशास. किमिव शशास? एकपुरीमिव, like a single city. He ruled the entire world because it was covered from all sides by sagara, by oceans and seas, as we say. Okay, understood? इदानीं किमपि वक्तव्यं भवति वा? सर्वे अनुगन्तुम् अवगमनं कर्तुं शक्नोति खलु? अस्तु, 31तमः श्लोकः पश्यामः. इदानीं दिलीपस्य पत्न्याः वार्ता आरब्धा. तस्य दाक्षिण्यरूढेन नाम्ना मगधवंशजा पत्नी सुदक्षिणेऽप्यासीदध्वरस्यैव दक्षिणा. मनोरमा भगिनी, कृपया व्याख्यां करोतु. ध्वनि न आयाति भगिनी. हाँ, श्रूयते श्रूयते. न श्रूयते भगिनी.
आन्तर्जाल समस्या काचित् वर्तते। पुनः एकवारं श्रूयते वा? मम ध्वनि आयाति खलु? आम्। हा, इदानीं वदतु। एकवारं श्लोकस्य पारायणं कृत्वा तस्य वाक्यं करोतु। तस्य दाक्षिण्यरूढेन नाम्ना मगधवंशजा पत्नी सुदक्षिणेत्यासीद् अध्वरस्य अध्वरस्येव दक्षिणा। इदानीं दिलीपस्य पत्नी सुदक्षिणायाः वर्णनं कृतवन्तः। सा मगधवंशे जाता। उत्तमम्। दाक्षिण्यरूपेण यदा विप्रान् दक्षिणां ददाति तदा तस्यां दाक्षिण्यम् इति गुणः, कश्चित् गुणः आसीत्, तेन सा प्रसिद्धा। इत्युक्ते दाक्षिण्यरूढेन, दाक्षिण्यम् इति वयं वदामः खलु, औदार्यं। दाक्षिण्यस्य गुणेन सा प्रसिद्धा। Is that correct? या, यतोहि पुनः एका कवि उपमां ददाति, अध्वरस्य दक्षिणा। यथा विप्रान् दक्षिणां ददाति तथा दक्षिणारूपेण सुदक्षिणा वर्तते इति न। अध्वरः इत्युक्ते यज्ञपुरुषः। यथा इति अस्माकं शास्त्रेषु कथ्यते, यावत् दक्षिणा न दीयते तावत् यज्ञः न समाप्यते। हाँ, तर्हि दक्षिणां विना यज्ञः सम्पूर्णः न भवति। तादृशमेव सुदक्षिणां विना अपि दिलीपः सम्पूर्णः नासीत् इति। अवगम्यते वा? दक्षिणारूपेण दिलीपस्य कीर्तिं पूरयति। उत्तमम्, उत्तमम्। निकुञ्ज, अध्वरस्य दक्षिणा पत्नी एव। म्यूट् अभवत् भवान्, पुनः एकवारं। अध्वरस्य दक्षिणा पत्नी एव, इतना कहना काफी होगा क्या? नहीं, किंतु आपको वो भी बोलना पड़ेगा कि क्यों उपमा दिया है। ये तो ठीक है, आपने बताया कि जैसे अध्वरस्य दक्षिणा इव पत्नी तेन कारणेन तापि प्रसिद्धा जाता, परन्तु केन कारणेन सा एतादृशं प्रसिद्धा जाता? यतोहि दक्षिणां विना यज्ञः कार्यस्य समाप्तिः न भवति, यज्ञः किञ्चित् पूर्णो न भवति। तादृशमेव सुदक्षिणां विना अपि दिलीपः अपूर्णः आसीत् इति कविः वक्तुम् इच्छति अत्र। अस्तु, तर्हि अद्यतन श्लोकद्वयं त्रयं वा वयं स्वीकुर्मः। द्वित्रिवारं वयं श्लोकस्य पारायणं कुर्मः, अनन्तरं तस्य व्याख्यां प्रति गच्छामः। तस्य पत्नी सुदक्षिणा आसीत्, तस्मिन् विषये कविना उक्तम्। इदानीं सः कीदृशी आसीत् एतदपि कविः वदति अत्र। कलत्रवन्तम् आत्मानम् अवरोधे महत्यपि
तया मेने मनस्विन्या लक्ष्म्या च वसुधाधिपः कलत्रवन्तम् आत्मानम् अवरोधे महत्यपि तया मेने मनस्विन्या लक्ष्म्या च वसुधाधिपः। अस्तु पद्मावती भगिनी एकवारं वदति वा मया सह? नमस्ते महोदय। नमस्ते। वच्मि अनुवदतु। अनुवदामि। कलत्रवन्तम् आत्मानं कलत्रवन्तम् आत्मानं द्विवारं कलत्रवन्तम् आत्मानम् अवरोधे महत्यपि अवरोधे महत्यपि अवरोधे महत्यपि कलत्रवन्तम् आत्मानम् अवरोधे महत्यपि कलत्रवन्तमात्मानमवरोधे महत्यपि तया मेने मनस्विन्या तया मेने मनस्विन्या तया मेने मनस्विन्या लक्ष्म्या च वसुधाधिपः लक्ष्म्या च वसुधाधिपः लक्ष्म्या च वसुधाधिपः। सम्पूर्णं श्लोकम् एकवारं वदतु। आं महोदय, अहमेव वदामि किल पद्मावती? इदानीं भवती एव वदतु। अन्या का आगच्छति? अनन्तरं तामपि आह्वयामि। आमां वदतु भगिनी। सा महोदय म्यूट् करोतु। सर्वे म्यूट् भवन्तु कृपया। पद्मावती भगिनी वदतु कृपया। आं महोदय। कलत्रवन्तमात्मानमवरोधे महत्यपि तया मेने मनस्विन्या लक्ष्म्या च वसुधाधिपः। उत्तम। मनोरमा भगिनी एकवारं। कलत्रवन्तमात्मानम् अवरोधे महत्यपि तया मेने मनस्विन्या लक्ष्म्या च वसुधाधिपः। उत्तमं। कृष्णप्रिया भगिनी एकवारं। महोदय। कलत्रवन्तमात्मानम् अवरोधे महत्यपि तया मेने मनस्विन्या लक्ष्म्या च वसुधाधिपः। आशुतोष महोदय। कलत्रवन्तमात्मानम् अवरोधे महत्यपि तया मेने मनस्विन्या लक्ष्म्या च वसुधाधिपः। उत्तम। भवानी भगिनी इदानीं पदच्छेदं करोतु। कलत्रवन्तम् आत्मानम् अवरोधे महति अपि तया एकवारं पुनः अन्तिमं पदं। तया महती अपि तदेव अहम् उक्तवती किल। महती अपि भवती किम् उक्तवती? ह्रस्वं भवति। महती अपि तया मेने मनस्विन्या लक्ष्म्या च वसुधा अधिपः। वसुधाधिपः समस्तपदमस्ति। तस्य पदद्वयं न करणीयम्। अस्तु। अत्र सन्धिः विषये वदतु कृपया। महती अपि यण् सन्धि। वसुधाधिप सवर्णदीर्घसन्धि। उत्तमम्। सः दिलीपः आत्मानं कलत्रवन्त्रं मेने इत्युक्ते मन्यते स्म। कलत्रम् अस्य अस्ति इति कलत्रवान् मतु प्रत्ययः। सो कलत्रम् इत्युक्ते भार्यावान् इति सः मन्यते। यदा भीमः स्वस्यं बलवन्तं मेने इति अर्थः। अतः दिलीपः कलत्रवन्तम् आत्मानं स्वम् आत्मानं कलत्रवन्तं मेने
अवरोधे महति अपि इति वदति। अत्र अवरोधः इत्युक्ते गति अवरोधक किञ्चित् नास्ति। अत्र अवरोधः इति पदस्य अर्थः भवति अन्तःपुरः, ये स्त्रियः भवति, हरम, as we say in English. So पूर्वस्मिन् काले राज्ञीषु बहवः स्त्रियः अन्तःपुरे भवन्ति खलु। तथापि दिलीपः किं वदति, कविः वदति, दिलीपस्य अन्तःपुरे यद्यपि बहव्यः स्त्रियः आसन्, तथापि केवलं सः मनस्विन्या इत्युक्ते सुदक्षिणया तथा लक्ष्म्या च एव मम स्त्रियः आसीन् इति एव भावयति। सामान्यरूपेण वयं किं चिन्तयामः, लक्ष्मी इत्युक्ते केवलं लक्ष्मी इति लक्ष्मीदेवी न, तस्य कुत्रापि लक्ष्म्याः पति इत्युक्ते राज्ञः राजा इति यं वर्णनं न प्राप्तुमः खलु। किमर्थं तर्हि कविः एवं वदति, लक्ष्म्याः पतिः किमर्थं वदति? अत्र वसुधा इति लक्ष्मी इति सः वदति, तेन कारणेन वसुधाधिपः इति पदस्य प्रयोगः अपि कृतः कविना। वसुधा इत्युक्ते पृथिवी, राजा तु पृथिवीपतिः इति मन्यते खलु। अत्र पृथिव्याः पतिः अपि भवति, सुदक्षिणायाः पतिः अपि भवति। एतौ द्वे एव तस्य कलत्रे आस्ताम् इति कविः वदति। So Dilipa was he was thinking that I am married or I have only two wives, one being Sudakshina and another being this entire my kingdom or the Prithvi, because he was a Prithvipati. By these two wives, he was thinking that I am a married person and I have two wives. In spite of him having a very large harem or antahpura full of many wives, but still he was considering only Sudakshina as a Pattamahishi as well as his Rajya Lakshmi as his wife. Okay, अवगन्तुं शक्नुवन्ति सर्वे? आं महोदय। पुनः एकवारम् अवरोधे अवरोधः इत्युक्ते अत्र अन्तःपुर. In spite of avarodha, in spite of there are many wives in the antahpura. So avarodha is the word and avarodha is the avarodha. Avarodha it is saptami. Avarodhe. Okay, avarodhe it's a saptami. Thank you. नमो नमः महोदय। तया तत्र पदम् अस्ति, तत् किमर्थं दत्तं तत्र तया? कारणकारणेन. He was finding himself having two wives by Sudakshina as well as Vasudha. Here it is mentioned as Lakshmiya, but in actual sense it is Rajya Lakshmi or Vasudha, his kingdom. By being the Adhipa of these two ladies, he was considering himself having two wives. Taya is a karanakarak vibhakti. Tena karanena yatra pradasya prayoga. Manasvinya? Vayam agachamah. This is the overall general I have given. Manasvinya iti manasvini iti padamasti. Dhradachitta. Manasvini. Dhradachitta. यथा अस्माभिः पूर्वस्मिन् श्लोके दृष्टं यत् सा दाक्षिण्यरूढेन प्रसिद्धा इति आसीत्। परचित्तानुवर्तिनी इति मल्लिनाथेन व्याख्या क्रियमाणा आसीत्। परछन्दानुवर्तिनी। सो परः इत्युक्ते अस्मिन् सन्दर्भे तस्याः पतिः एव। तस्याः पत्युः इच्छानुसारिणी सा वर्तनं करोति।
अनयोः मध्ये कोऽपि भेदः नासीत्। यथा दिलीपः इच्छति तादृशमेव सुदक्षिणा अपि इच्छति। तयोः मध्ये सामञ्जस्यम् आसीत्, सामञ्जस्य भावः आसीत्, कोऽपि भेदभावः नासीत्। So both were thinking in the same line. They were not going opposite to each other. So, and that is the reason he was considering Sudakshina as his only wife, along with his kingdom. And Manaswini have two meaning having a strong will, Dradachittam Yasyasa. And in here, in this case, because he was also following, or what I say, he was actually how do you say? He was Hattasyaha Vartanam Kimasi Patyuhu Ichhanusarinam Vartanam Asi. Mene means Mene is Manyatesma. He was considering himself to be the husband of two wives, in spite of having so many wives in his harem. Avarodha ityukte antahpura mahati api. In spite of having so many wives in his harem, he was considering Sudakshina and this Vasudha, his kingdom, as his only wives, two wives. And by this, he was considering as that he's married to he's an husband of these two wives. Kalatravantram asya asti iti tadhitanta padam matu pratyanta shabda. Vayam agamishyama chinta मास्तु. धन्यवादः महोदय, इदानीं स्पष्टमस्ति. सामान्यार्थः कृष्णप्रिया भगिनी वदति वा? आं महोदय, राज्ञः दिलीपस्य अन्तःपुरवर्गे अनेकाः स्त्रियः आसन्, परन्तु सः स्वस्य चित्तस्य अनुवर्तिन्या सुदक्षिणाया एवं राज्यश्रिया भूमिं च स्वं भार्यावन्तं मनुते स्म. So by these two, he was considering himself as an husband. He was thinking to himself from his heart that he has two wives. Only two wives, one being Sudakshina and one being Vasudha, Rajalakshmi. Because this is there must be some doubt in the mind why Lakshmi Padam has come, because generally it is generally associated with Vishnu. So no one can say to the king that he is the husband of Lakshmi. And that is why Kavi has clarified it by using the Padam Vasudhadhipaha. Why he has used this Lakshmi as a Padam? Because he was Vasudhadhipaha. Vasudhayaha Adhipaha. Vasudha ityukte Prithvi. Ashutosh Mahoday, Kripya Bhavartham Patatu. Can you hear me? Yeah, we do. Yeah. Rajnyah Dilipasya Antahpurvarge Anekaah Striyah Asan. Bhavartha Patatu. Rajnyah Dilipasya Antahpure Anekaah Striyah Asan. Parantu Sah Sudakshinaam Rajalakshmim Tasya Rajyam Cha Patnitven Parigrahya Atmanam Bahupatnikam Manutesma. Patni Sudakshina Patyuh Ichhanuvartini Asit. Evam Anekasu Patnishu Sudakshina Tasya Priya Asit. Avagantum shakyate va? Sarvam shlokam asti. Tari astu. Angla bhashayam ka patati? पठामि वा? अन्येभ्यः अवसरः मया दातव्यम्. उषा भगिनी अस्ति वा? जी जी, पठतु. नमो नमः. नमो नमः. आङ्ग्लभाषायाम्.
He, the lord of the earth, though he had a large harem, regarded himself as having a wife by her, a high-minded lady, and by the goddess of royal fortune. अवगन्तुं शक्यते वा? जी। आं महोदय। अस्तु, इदानीं व्याकरणप्रत्यये विषये वयं गच्छामः। वाक्यविश्लेषणं वयं कुर्मः, विभक्तयः विषये अपि पश्यामः। का वदति कृष्णप्रिया भगिनी? वाक्यविश्लेषणं विभक्तयः च। विभक्ति कलत्रवन्तम्। आदौ किं करणीयं? क्रियापदं। क्रियापदं, हा, तिङन्तं। क्रियापदम् अद्य मनस्विन्य कलत्रवन्तमात्मान मेने मन्यते स्म। ओके, अस्तु महोदय। मेने प्रथमा विभक्त्या महती लक्ष्मी वसुधाधिपः। उत्तमं। वसुधाधिपः। द्वितीया कलत्रवन्तं आत्मानं। उत्तमम्। आत्मानं एव आत्मानं। अस्तु। तृतीया अव्ययानि। तृतीया नास्ति। नास्ति वा? तृतीया महती महती तृतीया तया तया अनन्तरं तया मेने मनस्विन्या लक्ष्म्या सर्वे तृतीया विभक्ति। क्षम्यताम्। अव्ययं च क्षम्यतां महोदय। चतुर्थी अस्ति वा? पञ्चमी अस्ति वा? चतुर्थी नास्ति, पञ्चमी नास्ति, षष्ठी नास्ति, सप्तमी अपि नास्ति। नास्ति वा? सप्तमी महती सप्तमी वा? अहं न जानामि। आत्मानं अनन्तरं किम्? अवरोधे सप्तमी एकवचनम्। अवरोधे अपि च सर्वे अव्ययानि। अत्र अन्वयार्थः आदौ वयं पश्यामः। वसुधाधिपः, भूपालकः, भूपतिः, पृथिव्याः पतिः इत्युक्ते अवरोधे, अंतःपुरवर्गे. This is a little bit different rather than we generally have it in mind. Avarodha is something like a barrier, but here it is not used as a in sense of a barrier, but antahpura iti. Mahati sati api, बहुसंख्यके अधिके सति अपि. महति बहुसंख्यकाः. मनस्विन्या दृढ़चित्तया अथवा तु पत्युः चित्तानुवर्तिनी. एतादृशः गुणः तस्याम् आसीत्. पति चित्त अनुवृत्त्यादि गुणवत्या इत्युक्ते तृतीया विभक्तौ अस्ति चेत् तादृशम् एव रूपं वर्तते. तया सुदक्षिणया लक्ष्म्या राज्यश्रिया च आत्मानं स्वं कलत्रवन्तं भार्यावन्तं मेने अमन्यत मन्यते स्म. आकांक्षं गृहं कोऽपि वदति वा? आशुतोष महोदय, भवान् प्रयत्नं करोतु, आकांक्षां करोतु. यतोहि अस्माभिः वाक्यविश्लेषणं विभक्ति च दृष्टम्. अनन्तरं एतस्य उपरि आकांक्षां स्थापयतु. वसुधाधिपः आदौ किं करणीयम्? आदौ किं करणीयं? प्रश्नाः पृष्टव्याः. क्रियापदं मेने
कह में कह कह मैंने मैंने वसुधाधिपः मैंने कम मैंने आत्मानं मैंने मैंने कीदृशं मैंने कीदृशम आत्मानं मैंने कीदृशम आत्मानं मैंने कलत्रवन्तं आत्मानं मैंने आत्मानं मैंने इदानीं तृतीया कया उत्तमं कया आत्मानं कलत्रवन्तं मैंने तया आत्मानं कलत्रवन्तं मैंने कीदृश्या तया कीदृशया तया मनस्विन्या तया पुनः तया लक्ष्म्या च तया इदानीं I'm only trying to place Mahati. So, kasmin sati सति अवरोधे अवरोधे महति अपि अवरोधे अपि च सः आत्मानं कलत्रवन्तं मेने कया मेने अथवा या वयं पदद्वयं स्वीकुर्मः तर्हि काभ्यां मेने मनस्विन्या लक्ष्म्या च स्वम् आत्मानं कलत्रवन्तं मेने मेने मन्यते स्म अमन्यत अत्र पश्यतु मेने कः मेने वसुधाधिपः मेने कम मेने आत्मानं मेने कीदृशं मेने कलत्रवन्तं मेने कया मेने तया मेने कीदृश्या तया मनस्विन्या तया पुनः कया च लक्ष्म्या च पुनः कया च सदक्षिण्या च कस्मिन् सति अपि महति अपि अस्तु अत्र पश्यतु चित्रं लिखितमस्ति अत्र मेने अत्र मेने आदौ पश्यन्तु कर्ता कः मेने वसुधाधिपः मेने कम मेने कलत्रवन्तं मेने और आत्मानं मेने विशेषणं कलत्रवन्तं अथवा तु आत्मानम् अधिकरणं कस्मिन् सति अपि सः मेने महती अवरोधे महती अपि सः आत्मानं कलत्रवन्तं मेने हेतुः कः तृतीया विभक्त केन कारणेन सः मेने तया च मनस्विन्या च लक्ष्म्या च आत्मानं कलत्रवन्तं मेने. So he considered himself the husband of only two wives, first being Sudakshina and second being the king, his kingdom, or the earth as his wife, or whatever belonged to his kingdom or the wealth of the kingdom. अस्तु वसुधाधिपः अवरोधे महति अपि तया मनस्विन्या लक्ष्म्या च आत्मानं कलत्रवन्तं मेने. So why, as Annapurna Bhagini asked, why taya? Because of two ladies, first being Sudakshina, second Lakshmya. Kena karanena, that is why Tritiya Vibhakti. अस्तु वसुधाधिपः व्याकरणंशाः समासस्य वयं पश्यामः. वसुधाधिपः वसुधायाः अधिपः षष्ठी तत्पुरुष समासः. ये समासान् विषये ज्ञातुम् इच्छन्ति, षष्ठी तत्पुरुष समासः. राज्ञः सुदक्षिणायाः पतिः पुनश्च राज्यलक्ष्म्या च पालकः इति. अधिकं पाति पालयति इति अधिपः. सो पाति पालयति प्रथमे श्लोके अस्माकं
वयं दृष्टवन्तः यथा सः वदति शिव पार्वती परमेश्वरौ एतयोः वर्णनं कथं क्रियमाणम् अस्ति। पार्वतीप परमेश्वरौ पार्वतीं पाति इति पार्वतीपः। So the person who is protecting Parvati is called Parvatipah, being a Shiva. And Lakshmyaha Parvatipah Rameshwaraha, Ramayaha Pati Rameshwaraha. So in the first, there can be three types of Vichedam we can do. In the first shloka, those who have joined with me from the first shloka, so Parvatipa Rameshwarau. Generally, we say Parvati Parameshwarau. We can understand Parvati being Parvati and Parameshwara being Shiva. So Parvati and Parameshwara being Jagatah Pitarau Aham Tau Vande iti Kavihi Vadati. Parantu bahujanaha etasya vigrahavakyam bhinna ritya api kurvanti. Parvatipaha Rameshwaraha, being two parents, Pitaraha, Jagataha Pitarau Vande, Pitaraha, Mata cha Pitaraha Bhavanti, Pita cha api Pitaraha Bhavanti. Ataha, yada vayam purvam artham vayam svikurmaha, tarhi Mata cha ekashesha samasha bhavati, tarhi Parvati Parameshwara Shiva Parvatyo bhavati. परंतु पिता च यदा वयं स्वीकुर्मः चेत् शिवः तथा विष्णुः। पुनश्च केचन जनाः एतदपि कुर्वन्ति, पार्वती परः मेश्वरः। पार्वती एव परः यस्य कृते सः। So this is the ultimate, Parvati is the ultimate for someone. एतस्य उपरि किमपि नास्ति, सः शिवः एव। Meshwarah, Mayaha Ishvara Meshwaraha. So still again Vishnu. So there are three types of Vigrahavakyam we can do of this particular Parvati Parameshwaro. Okay. Similarly, here also Adhipaha, Vasudhayaha Adhipaha, Rajalakshmyacha Palakaha, Adhipaha, Adhikam Palayati, Pati iti Adhipaha. So अधिपः अकारांत पुल्लिंग प्रथमा विभक्ति एकवचन। अवरोधे, अवरोध इति शब्द अकारांत पुल्लिंग सप्तमी विभक्ति एकवचनम। महति तकारांत शब्द भवत् शब्दवत् भवत् महत् शब्द तस्य सप्तमी विभक्ति। महति यदा भवत् शब्दस्य सप्तमी भवति भवति तादृशमेव तकारांत महत् शब्द तस्य सप्तमी विभक्ति। अवरोधे महति अपि बहुवल्लभाः राजानः। तस्मिन् समये बहुवल्लभाः इत्युक्ते बहवः स्त्रियः आसन्, ते दृशाः राजानः। तस्मिन् काले एव एतादृशमेव संयोगः आसीत् यत् राजानः किञ्चित् तस्य कार्यकाले अपि भवति तदा अन्य राजानः ये पावरफुल ये राजाः भवति तेन सह तस्याः तेषां पुत्र्याः विवाहम् अपि कारयन्ति स्म। एतेन कारणेन राज्य पॉलिटिक्स यदा वयं वदामः तेन कारणेन अपि बहव्यः स्त्रियः भवन्ति। यतोहि अस्माभिः पूर्वं दृष्टं ये सर्वे रघवः ये सन्ति ते परिणेतुः प्रसूतये इति अस्माभिः दृष्टम्। दिलीपः केवलं सन्तानार्थये एव ते सः परिणीतवान् इति। तस्य कोऽपि कामेच्छा नासीत्, केवलं मम राज्यस्य मम वंशः अग्रे भवेत्, अग्रे जायमानः भवेत्, मम राज्यस्य भारमपि कोऽपि वहेत् अग्रे। तादृशम् एव अनेन कारणेन
ते सर्वे राजानः ते सर्वे रघवः परिणयम् अपि कुर्वन्ति। अस्तु, मनस्विन्या प्रशस्तं प्रशस्तं मनः अस्या अस्ति इति मनस्विनी। सो प्रशस्तम इत्युक्ते प्रशंसनीयं, मनः अस्य अस्ति इति मनस्विनी। तद्धितवृत्ति मनस् अधिकं विनी प्रत्यय अनन्तरं स्त्री प्रत्यय गिप् प्रत्यय। यतोहि स्त्री लिंग अस्ति अत्र, मनस्विन् इति शब्दः भवति, अनन्तरं तस्य यदा वयं स्त्री प्रत्ययः योजयामः चेत् मनस्विनी इति भवति गिप् प्रत्ययः। ईकारान्त स्त्री तृतीया विभक्ति एकवचन। लक्ष्म्या ईकारान्त लक्ष्मी शब्दः तृतीया विभक्ति एकवचनम्। आत्मानं नकारान्तः आत्मन् शब्दः द्वितीया विभक्ति एकवचनम्। कलत्रवन्तं कलत्रम् अस्य अस्ति इति, कलत्रवान् मतु प्रत्ययान्त शब्दः तम्, तद्धितवृत्तिः कलत्र मतु प्रत्यय कलत्रवर्त् इति प्रातिपदिकं भवति। मेने मन ज्ञाने इति धातोः कर्तरि लिट् लकारूपं प्रथम पुरुष एकवचनम् आत्मनेपदिनः। मन ज्ञाने इति धातुः तस्य कर्तरि लिट् लकारूपं प्रथम पुरुष एकवचनम् आत्मनेपदिनः। अस्तु, अस्मिन् श्लोके कोऽपि सन्देहः अस्ति वा? न महोदय। अस्तु, एकवारम् अस्य पारायणं कुर्मः। कलत्रवन्तम् आत्मानम् अवरोधे महत्यपि तया मेने मनस्विन्या लक्ष्म्या च वसुधाधिपः। कलत्रवन्तम् आत्मानम् अवरोधे महत्यपि तया मेने मनस्विन्या लक्ष्म्या च वसुधाधिपः। अवगम्यते वा? आम् महोदय, श्लोक। हाँ, महोदय, एक शंका अस्ति। बहुवल्लभाः राजानः, वल्लभा इत्युक्ते अपि राजा? न, बहुवल्लभाः इत्युक्ते स्त्रियः। ये राजानः समीपे, ये राजानः समीपे बहवः स्त्रियः आसन्, तस्मिन् समये ये बहुवल्लभः राजानः इति नाम्ना प्रसिद्धाः आसन्। The kings having many wives. Many wives. So Vallabha means not king. No. Bahuvallabha having many wives. Many Those wives. kings having many wives. Many wives. Astu. धन्यवादः। इदानीं सः राजा दिलीपः बहु गुणवान् आसीत्। गुणानां वर्णनं कविना क्रियते। तस्य पत्नी अपि तस्य चित्तानुवर्तिनी आसीत्, परन्तु तयोः सन्तानः नासीत्। अनेन तौ दुःखितः। तस्य दिलीपः आत्मानुरूपं पुत्रमिच्छति। किं वदति कविः? तस्याम् आत्मानुरूपायाम् आत्मजन्म समुत्सुकः विलम्बितफलैः कालं सनिनाय मनोरथैः। तस्याम् आत्मानुरूपायाम् आत्मजन्म समुत्सुकः विलम्बितफलैः कालं सनिनाय मनोरथैः। पुनः एकवारं शुभा भगिनी अनुवदति वा? तस्याम् आत्मानुरूपायाम् द्विवारं तस्याम् आत्मानुरूपायाम् आत्मजन्म समुत्सुकः
आत्मजन्म समुत्सुकः तस्यामात्मानुरूपायामात्मजन्म समुत्सुकः तस्याम् आत्मानुरूपायां आत्म आत्मजन्म समुत्सुकः विलम्बितफलैः कालम् विलम्बितफलैः कालम् विलम्बितफलैः कालम् सनिनाय मनोरथैः सनिनाय मनोरथैः सनिनाय मनोरथैः संपूर्ण श्लोकं वदतु एकवारं तस्यात्मानुरूपाय ध्यानेन मया पदच्छेदः अत्र दत्तमस्ति तेन अनुसारेण करोतु तस्याम् आत्मानुरूपायाम् आत्मजन्म समुत्सुकः विलम्बितफलैः कालम् सनिनाय मनोरथैः उत्तमम् बहु दीर्घम् इति पदं विद्यमानः अस्ति अनेन मया पदच्छेदः अपि दर्शितं यत् सर्वे वक्तुं शक्नुवन्ति अस्तु भवानी भगिनी एकवारं श्लोकं पठतु तस्यामात्मानुरूपायाम् आत्मजन्म समुत्सुकः विलम्बितः फलैः कालं सनिनाय मनोरथैः धन्यवादः भुवनेश्वरी भगिनी एकवारं श्लोकं वदतु नमस्कारः महोदय स्वागतं तस्यामात्मानुरूपायाम् आत्मजन्म समुत्सुकः विलम्बितः फलैः कालं सनिनाय मनोरथैः उत्तमम् अस्मिन् श्लोके एकमेव सन्धिः अस्ति कः वदति का वदति वा विलम्बितफलैः कालं विसर्गस्य जिह्वामूल्यम् उत्तमं विसर्गस्य जिह्वामूल्यम् अनुस्वारसन्धिः अपि अस्ति कालं वयं सामान्यसन्धि वयं न वदामः सर्वे जानन्ति एव अनुस्वारसन्धिविषये कोऽपि न वदन्ति इदानीम् अस्तु अस्य श्लोकस्य को अर्थः दिलीपः किं चिन्तयति तस्याम् आत्मानुरूपायां सुदक्षिणायां तस्यां पत्न्यां सः आत्मजन्मसमुत्सुकः स्वकीयम् अनुरूपं पुत्रम् इच्छति दिलीपः he was expecting a son from his wife who was very beloved to her and who was definitely working or acting according to Dilipa's wishes and both were in coordination with each other, right? But in spite of that they were not begetting any son. So what is Kavi saying is, so vilambita falaihi manorathaha manasaha rathaha, the ichha, the wishes, manorathaihi vilambita falaihi. So manoratha ichha yaha vilambita falaha. So the ichha was their wishes was getting delayed, and by that he was ninaya is yapitavan. He was expecting he was passing the time in waiting that his wish will get fulfilled soon of getting her wife begetting him a son. So he was expecting her wife Sudakshina to get him a son similar to him, Atmas Janma Samutsuka. He was expecting her to be pregnant with a putra or with a son. But his wish was, the phalam of her wish was getting delayed, and he was just passing of his time waiting that his wish may fulfill sooner. Okay. Any doubt in this?
यदा सन्देहः भवति चेत् पृच्छतु। महोदय तत्र निनाय इत्युक्ते हाँ, वयं व्याकरणंशः पश्यामः। अस्य श्लोकस्य अर्थः अवगम्यते वा? आम् महोदय। निनाय इत्युक्ते यापितवान्, he was killing the time in expecting a son from his wife because he doesn't have any option. So he was just expecting that his wife should beget him a child like himself, like Dilipa himself. आत्मजन्म समुत्सुकः सः पदस्य वयं विवरणं कुर्मः। विशेषणं भवति वा? सः दिलीपः। So what is said in our Shastra that the father himself comes as a putra from his wife. So he wanted himself a son like himself from his wife. So that is the reason Atmanah Janma, he was very eager that he should be getting his son from his wife. इतोपि पत्न्याः विषये अपि तत्र दत्तम् आत्मानुरूपायां। तस्याम् आत्मानुरूपायां, because he was very beloved to him. It is not that they were always fighting, but he was he was loving, both of them loving each other, and she was also acting as per the wish of Dilipa. Rather, both were acting in each other's wishes. Then there is a question why we are not getting any progeny. So accordingly, but at that time there was nothing to be done. So they were waiting for that wishes to be completed, and they were passing that time. So kalam ninaya ityukte yapitavan. Is ninaya from ni dhatu? Yes, niya prapane dhatu. राजा दिलीपः स्वपत्न्यां सुदक्षिणायां पुत्रोत्पत्तिम् इष्टवान्, परन्तु फलप्राप्तौ विलम्बः अभवत्। एवमेव बहूनि दिनानि यापितवान्। सामान्यार्थः। आत्मा वै जायते पुत्रः इति श्रुतिवाक्यम्। श्रुति वेदे इति लिखितमस्ति, यथा पुत्रः यदा पिता पुत्रं स्व आत्मानम् एव पुत्ररीत्या इच्छति, यथा स्व आत्मानम् एव पुत्ररूपेण प्राप्नोति स्वपत्न्या, तादृशमेव राजा दिलीपः स्वस्य मनो अनुकूलायां भार्यायां सुदक्षिणायां स्वसदृशं पुत्रम् इष्टवान्. He was expecting from his wife, beloved wife, a son like himself. परंतु प्रतीक्षां कुर्वन् बहूनि दिनानि यापितवान्. So he was waiting eagerly, and many days passed. पुत्रोत्पत्ति न जाता. कुतः एतावान् विलम्बः इति चिन्तयति स्म. Why there is so much of delay in getting the son? At that time, what was there? There was not this fertility center that he can go and consult. So at that time, only one thing, whatever be the reason, whatever be the problem, they were always consulting their guru. So Surya Vamshasya Guruhu Asit Vasishtha. So now they will go to their Guru Vasishtha to get the his advice what to do, how to beget a son. Okay. Ever longing for the birth of a son from her, his worthy consort, he passed his days in hopes, the realization of which was long delayed. वाक्य विश्लेषणं विभक्ति पठतु. कोऽपि पठति वा? कासः भवति अद्य.
अहं पठामि वा महोदय? हाँ, पठतु। वाक्यविश्लेषणं विभक्तिश्च क्रियापदं विनाय, विनाय इत्युक्ते यापितवान्, विभक्तिः प्रथमा विभक्तिः किं किम् अस्ति अत्र? सः आत्मजन्म समुत्सुकः, द्वितीया विभक्तिं कालम् अस्ति, तृतीया विभक्तिं विलम्बितफलैः मनोरथैः, सप्तमी विभक्त्यां तस्याम् आत्मानुरूपायाम्। इदानीम् आकाङ्क्षां करोतु। अन्वयः कथं करणीयं? निनाय क्रियापदं, कः निनाय? सः निनाय। कीदृशं सः? क्षम्यतां, कीदृशः सः? आत्मजन्म समुत्सुकः। उत्तमम्। किं निनाय? उत्तमम्। कालं निनाय। किं निनाय? कालं। कालं निनाय। केन? बहुवचनमस्ति। केन विभक्ति रूपाणि वदतु। कैः। कैः। कैः कालं निनाय विलम्बितफलैः। आदौ मनोरथैः। मनोरथैः। मनोरथैः कीदृशं? मनोरथस्य ऐ एतस्य पदस्य विशेषणमस्ति विलम्बितफलैः। इदानीं कीदृशैः वा? कीदृशैः मनोरथैः विलम्बितफलैः मनोरथैः। तस्यां निनाय इत्युक्ते तस्यां। पुनः कीदृश तस्याम् इत्युक्ते सप्तमी कीदृश्यां तस्याम् आत्मानुरूपायां तस्याम्। अवगम्यते वा? आम् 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 महोदय। इदानीम् अत्र पश्यतु। निनाय आत्मानुरूपायां तस्याम् आत्मजन्म समुत्सुकः सः विलम्बितफलैः मनोरथैः कालं निनाय। अस्तु। So he was expecting her wife to beget a son like him, and because there was a delay, he was just expecting that his wish should be fulfilled and was waiting for it to happen. इदानीं व्याकरणंशाः समासाश्च। आत्मानुरूपायाम्, आत्मनः अनुरूपा, षष्ठी तत्पुरुष समास। यतोहि सप्तमी विभक्ति अस्ति चेत् तस्याम् आत्मनः अनुरूपा, according to him. Anurupa, he changed, so he was molding herself according to Dilepa. So Anurupa. Atmajanma samutsukah. Atmajanma iti pratham padam, Atmajanman iti pratipadikam. Atmanaha janma yasya asau. Atmanaha, this is a bahurihi samasah. ध्यानेन शृण्वन्तु। ये समासाः ज्ञातुम् इच्छन्ति, अन्यथा चिन्ता मास्तु। आत्मनः जन्म यस्य असौ इत्युक्ते अदस् इति शब्दस्य प्रथमा विभक्तौ। आत्मनः जन्म यस्य सः इप भवति। आत्मजन्म इति पुल्लिङ्गपदमस्ति। आत्मजन्मन् इति प्रातिपदिकं भवति। आत्मजन्मा, आत्मजन्मानौ, आत्मजन्मानः। सो जन्मन् साधारण रूपेण नकारान्त नपुंसकलिङ्गे भवति, परन्तु यदा बहुव्रीहि समासे भवति चेत् तस्य पुल्लिङ्गत्वं स प्राप्यते। अतः अस्य आत्मनः जन्म यस्य सः आत्मजन्मा, आत्मजन्मन् इति प्रातिपदिकम् आत्मन् इति पदस्य अनुसारेण चलति। आत्मा, आत्मानौ, आत्मानः। अस्तु। Asau and saha are interchangeable, right?
Yes, asau is other shabda and saha is tat shabda. There is a little bit of difference between these two in the usage, but we can interchange. Saha is generally used. Yes, No, saha. saha is generally used when it is not seen in front of your eyes. So when it is seen, when we say here, eshaha, etat shabda, little far, then you can use asau balakaha, adas shabda. Then saha shabda, which we cannot see, saha shabda, saha balakaha, saha ramaha, sa balakaha, so which we cannot see, and but we are referring to. So you have used asau just to give a variety. Yeah. निकुंज आत्मनः षष्ठी विभक्ति, आत्मन षष्ठी और पंचमी, षष्ठी both, but आत्मनः अपने जैसा. Okay. क्योंकि अपने से तो जन्म नहीं होता, अपना जन्म होता है. अपनी आत्मा का जन्म अपनी भार्या से होता है. सप्तमी तत्पुरुष समास अकारांत पुल्लिंग प्रथमा एकवचनम. आत्मजन्मनि समुत्सुकः. विलंबित फलैः, विलंबितं फलं येषां ते अथवा विलंबितानि फलानि येषां ते, ते अथवा अत्र तानि, ते पुल्लिंग शब्द बहुवचनम. विलंबितानि फलानि अपि भवितुम् अर्हति, विलंबितं फलम् अपि भवितुम् अर्हति. येषां ते विलंबित फलाः तैः, तृतीया बहुवचनम. मनोरथ इत्यस्य विशेषणं. बहुव्रीहिः समासस्य भवति. अकारांत पुल्लिंग शब्द तृतीया बहुवचनम. मनोरथैः, मनसः रथाः इव मनोरथाः, अथवा तो मन एव रथः अत्र इति. अस्य विग्रहवाक्यं द्विधा भवति. मनसः रथः षष्ठी अथवा इति उपमानोत्तरोपदकर्मधारय समास. मनसः रथः इव, मनः एव रथः अवधारणा पूर्वपद कर्मधारय समास. तस्यां दकारांत. Options. So you can write either of them. Okay. Manasah ichha, if you want to say manorathaha manasah ichha, but here it is given why it is manorathaha can have, because manasah gati ratham eva asti iti ullikhitam asti. So it is running like a rath or chariot. Itastatah gacchati. कालम कारांत पुल्लिंग द्वितीया एक वचनम. सह दकारांत तत् शब्द पुल्लिंग प्रथमा एक वचनम. निनाय मी अणिय इति प्रापणे धातुः. कर्तरि लिट् परस्मैपदिनः प्रथम पुरुष एक वचनम. अस्तु, अवगन्तुं शक्यते वा? आं महोदय. सूत्री एकवारं तस्य पारायणं कुर्मः. आशुतोष महोदय, भवान् वदतु कृपया श्लोकम्. तस्याम् आत्मानुरूपायम् आत्मजन्म समुत्सकः विलंबिता फलैः कालं सनिनाय मनोरथैः. ध्यानेन शृण्वन्तु. तस्याम् आत्मानुरूपायाम् आत्मजन्म समुत्सुकः. तस्याम् आत्मानुरूपायाम् आत्मजन्म समुत्सुकः विलंबितः फलैः कालं सनिनाय मनोरथैः. तस्याम् आत्मानुरूपायाम् आत्मजन्म समुत्सुकः विलंबितः फलैः कालं सनिनाय मनोरथैः. So what we can do is either we can split
like tasyam atmanurupaayam atmajanma samutsukah. This is for ourself, for our understanding. But what is written here is tasyamatmanurupayam atmajanma. Matmajanma. It's not atmajanma, we say for our understanding. Tasya matmanurupayam atmajanma samutsukah. Okay? So I spoken so that everyone can understand and according to the Padacheda. But how it is to be pronounced, just as it is written in the shloka. If you is going to split the shloka, the chandas will be going haywire. So, tasya matmanu rupa yam matma janma sukha. These are small deviations, you have to keep it in mind. Okay. Do you have the time to continue for one more? Kartum ichchati va? Yes. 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 Astu. इदानीं सः अनुष्ठानं चिकीर्षन्ति. स किं करोति इति सः अत्र अस्मिन् श्लोके कविः वदति. संतानार्थाय विधये स्वभुजादवतारिता तेन धुर्जगतो गूर्वी सचिवेषु निचिक्षिपे. संतानार्थाय विधये स्वभुजादवतारिता तेन धूर्जगतो गूर्वी सचिवेषु निचिक्षिपे. का वदति मया सह? को वदति वा? अन्नपूर्णा भगिनी, न अन्नपूर्णा भगिनी इदानीं वदतु. आम्. पटलम् उद्घाटयतु इदानीं. कथम् आह्वयामि भवन्तं सर्वां? वदतु. संतानार्थाय विधये स्वभुजादवतारिता तेन धूर्जगतो गुर्वी सचिवेषु निचिक्षिपे. उत्तमम्, उत्तमम्. धन्यवादः. शोभा भगिनी वदतु. संतानार्थाय विधये स्वभुजात् अवतारिता तेन धूर्जगतः गुर्वी सचिवेषु निचिक्षिपे. उत्तमम्. कृष्णप्रिया भगिनी. संतानार्थाय विधये स्वभुजादवतारिता तेन दूर्जगतो गूर्वी सचिवेषु निचिक्षिपे. उत्तमम्. भुवनेश्वरी भगिनी. आम् महोदय. संतानार्थाय विधये स्वभुजादवतारिता तेन धूर्जगतो दूर्वी सचिवेषु निचिक्षिपे. उत्तमं. भवानी भगिनी. आम् महोदय. संतानार्थाय विधये स्वभुजादवतारिता तेन दूर्जगतौ गुर्वी सचिवेषु निचिक्षिपे. उत्तमं. तेन धूर्जगतो गुर्वी धुः जगतः गुर्वी. तेन दूर्जगतो गुर्वी सचिवेषु निचिक्षिपे. उत्तमं. धन्यवादः. यहाँ पदच्छेदः पश्यतु. संतानार्थाय विधये स्वभुजात् अवतारिता तेन धुः जगतः गुर्वी सचिवेषु निचिक्षिपे. संधयः को वदति? आशुतोष महोदय. म्यूट अनम्यूट. भवान् म्यूट अस्ति, अनम्यूट भवतु. स्वभुजादवतारिता जस्तु संधि.
धुर जगतो विसर्ग रेफा रेफादेश जगतो गुर्वी विसर्ग उत्तम भवति I think that's all. विसर्गस्य उत्तम केन कारणेन भवति महोदय? विसर्गस्य उत्तम विसर्गस्य परे हश् भवति। हसि च मृदुव्यञ्जनम् अस्ति। मृदुव्यञ्जनम् अस्ति। संतान अधिकम अर्थाय सवर्ण दीर्घ सन्ति, संतानार्थाय सवर्ण दीर्घ सन्ति। स्वभुजात् अधिकम अवतारिता जष्ट्वम धुः अधिकम जगतः विसर्गस्य रेफादेशः, जगतः अधिकम गुर्वी विसर्गस्य उत्वम अधिकम गुणादेशः। सामान्यरीत्या वयं किं कुर्मः, विसर्गस्य उत्वं भवति परन्तु अनन्तरं जगतो गुर्वी जगतो ओकार अपि अस्ति, केन कारणेन ओकार भवति एतदपि अस्माभिः वक्तव्यं खलु। उकार एव नास्ति अत्र, अस्य गुण भवेत् अनन्तरम् ओकार भवति, गुणादेशः इति वक्तव्यम्। सः किं करोति इदानीं संतानार्थाय for getting the progeny विधिः अनुष्ठानं किमपि कर्तुं तौ दंपती चिकीर्षतः। तर्हि स दिलीपः किं करोति, स्वभुजात् अवतारिता, स्वभुजात् अपने कंधे से जो बोझ था उसको निकाल दिया, नीचे उतार के रखा। स्वभुजात् अवतारिता धुः जगतः गुर्वी। धुः इत्युक्ते व्हाट यू से धुरी, धुः इत्युक्ते यदा वयं वदामः धुरी अपि भवति। व्हाट यू से when the bullocks are taking plowing the field, you have kept that wooden plant over hull, as we say in Hindi, so it is also called dhuhu. And bhar or vajan, it is also called dhuhu in this same. Gurvi ityukte mahat, bahut dushkarah bharah, tena जगतः दुष्करः भारः स्वभुजात् अवतारिता एवं स्वस्य सचिवेषु निचिक्षिपे. So he handed over them for the time being the reign of his kingdom, so that they can concentrate on the puja vidhi to get the son. Okay, santanarthaya विधये, विधि अनुष्ठानं यत्किमपि कर्तव्यं भवति तेन कारणेन समयः दातव्यः खलु। अतः स्वभुजात् राज्यभारं, जगतः यदा राज्यभारं करणीयः अस्ति चेत् बहु दुष्करं भवति। स्वभुजात् अवतारिता राज्यभारं तेन तस्य सचिवेषु निचिक्षिपे, क्षिप्तवान्, I mean he gave it to them for the time being. साधारणर्थः पुत्र प्राप्त्यर्थम् अनुष्ठानं कर्तुं राजा दिलीपः स्वस्य राज्यस्य कार्यभारं स्वस्य आमात्येषु निहितवान्. So he gave them for some the time being, till the time he was out for the doing the अनुष्ठान. मनोरमा भगिनी भावार्थः कृपया पठतु। संतानलाभाय करणीये अनुष्ठाने विलम्बः न करणीयः। तदर्थं गुरोः वसिष्ठमुनेः उपदेशः प्राप्तव्यः इति निश्चितवान् दिलीपराजः। अतः सः पृथ्वीपालनरूपं महान्तं भारं कश्चित् कालं
कंचित कालम यावत् मंत्री अमात्रेषु इकार उकार मंत्र्यमातेषु निक्षिप्तवान्. It is not kshiptavan is just to throw. It is here is not throwing. It is bestowing, handing over. With a view to perform some religious rite that he might obtain a son, he took down from his arms the heavy yoke of the world. He withdrew himself from the heavy task of governing the world and entrusted it to his ministers. Okay. श्लोकस्य अर्थः अवगम्यते वा? संतानार्थाय विधये विधेये यत् किमपि अनुष्ठान कार्यमस्ति तेन कारणेन स्वभुजात् from his shoulder avatarita to get it down तेन धूः जगतः गुर्वी गुर्वी इत्युक्ते महान्तं भारं धूः इत्युक्ते भारं गुर्वी महान दुष्करं भारम अथवा महान्तं भारम जगतः भारम सचिवेषु निक्षिपे. So handed over for the time being till the time they both are out to do the अनुष्ठान. महोदय तत्र धूः इत्युक्ते धुरी अस्ति, गुर्वी अस्ति चेत् भार महत् गुर्वी इत्युक्ते दुस्तरः भारः, धूः इत्युक्ते भारः एव, परन्तु गुर्वी इस् दुस्तरः भारः, दुस्तरः गुर्वी इति. महान्तं तेन भारः. कारणेन एव तत्र तेन अवतारिता अस्ति, गुर्वी अस्ति चेत् अवतारिता अस्ति. गुर्वी इकारांत स्त्रीलिंग शब्द. गुर्वी की वजह से नहीं है, धुर की वजह से, बिकॉज धुर इज स्त्रीलिंग. धुर भी स्त्रीलिंग है, अवतारिता भी स्त्रीलिंग है जी. तेन अवतारिता, परंतु का अवतारिता? गुर्वी धुः अवतारिता. कीदृशी ही धुः? गुर्वी धुः. ओ धन्यवाद. अस्तु, या अस्माभिः दृष्टः. वाक्यविश्लेषणं विभक्तिश्च भुवनेश्वरी भगिनी कृपया पठतु. धुर को हिंदी में जुआ कहते हैं, मुझे अभी याद आया, जो दो बैलों के ऊपर रखते हैं. हाँ वही. हल या जो जोतते हैं ना, हाँ, हल तो पीछे होता है, जो जुए से पीछे बांधते हैं उसको. हाँ, जो बांधते हैं वो जुआ. मुझे शब्द याद नहीं आ रहा था, इसलिए I was stuck between Sanskritam and English. Okay. वाक्यविश्लेषणं का पठति? भुवनेश्वरी भगिनी वा पठतु. पठामि. क्रियापदं in English also I think it is yoke. Hal is the one that comes behind. Yes, yoke. The one here is yoke. पठतु भगिनी. क्रियापदं निशिक्षिपे. विभक्तिः प्रथमा विभक्ति अवधारिता धूः गुर्वी. तृतीया तेन. चतुर्थी विभक्ति अत्र संतानार्थाय विधये. पंचमी सभुजात्. षष्ठी जगतः. सप्तमी सचिवेषु. उत्तमम्. इदानीम् अन्वयार्थः पश्यामः. संतानार्थाय पुत्रप्राप्तिः एव प्रयोजनं यस्य तस्मै संतानार्थाय. संतानार्थम् इति प्रातिपदिकं भवति, तस्य चतुर्थी विभक्ति. अत्र बहुव्रीहि समासरूपेण आगच्छति. पुत्रप्राप्तिः एव प्रयोजनं यस्य तस्मै. विधये अनुष्ठानं कर्तुं तौ गच्छतः. स्वभुजात् निजबाहोः पंचमी विभक्ति. अवतारिता अवरोपिता was to descend. He taken down, descend, lessen the bhara of reign of the Rhine kingdom. Jagatah lokasya gurvi durbharah bharah इत्युक्ते धुः प्रजापालन रूपः कार्यभारः. तेन चक्रवर्तिना दिलीपेन सचिवेषु मंत्रीषु
निचिक्षिपे स्थापिता अथवा निहिता। इदानीं अन्वयक्रमः कः करोति? भुवनेश्वरी भगिनी करोति वा? आकांक्षाक्रमेण अन्वयः? न महोदय, अहं न कर्तुं शक्यते। अस्तु, कृष्णप्रिया भगिनी प्रयत्नं करोमि महोदय। करोतु। वाक्यविश्लेषणं विभक्तयः पश्यतु अत्र। अनन्तरम् आदौ अस्माभिः किं करणीयं? तिङन्तम् अथवा क्रियापदं स्वीकर्तव्यं। यदि श्लोके अस्ति चेत् उत्तमम्, अथवा अन्यथा वयम् अध्याहर्तव्यम्, अस्माभिः अध्याहर्तव्यम्। अस्ति, भवति एतादृशानि क्रियापदानि। परन्तु अत्र तु साक्षात् अस्ति, निचिक्षिपे। इदानीम् आदौ प्रथमा विभक्तौ ये पदानि सन्ति, यानि पदानि सन्ति? अवतारिता, दुः, गूर्वी। स्त्रीलिङ्गे अस्ति चेत् का निचिक्षिपे प्रथमं दुः धुः निचिक्षिपे। तदनन्तरं पुनः का दुः। Now these are two विशेषणम्। ओके, गूर्वी विशेषणं। कीदृशी धुः, गूर्वी दुः। पुनः कीदृशी दुः, अवतारिता दुः। तृतीया केन निचिक्षिपे। तेन इत्युक्ते अत्र तेन मिनिस्टर्स्। कस्य वर्णनं भवति अत्र? दिलीपेन। he wants to give his duties to the ministers. तो दिलीपेन तेन केन निचिक्षिपे, तेन निचिक्षिपे, दिलीपेन निचिक्षिपे। चतुर्थी अस्य प्रश्नः संतानार्थाय विधये। सो प्रश्नः कया इत्युक्ते तृतीया चतुर्थी विधये। कस्मै अथवा तु किमर्थं? किमर्थं अवतारिता अथवा किमर्थं निचिक्षिपे अवतारिता। पुनः किमर्थं विधये संतानार्थाय निचिक्षिपे। पंचमी स्वभुजात् कस्मात् विधये। कस्मात् अवतारिता स्वभुजात् अवतारिता। षष्ठी जगतः। षष्ठी कस्य अवतारिता। कस्य धूः? स्वभुजा दुः वा? कस्य धूः? जगतः धूः। पंचमी सचिवेषु कस्मिन् तस्य बहुवचन रूपं किं? कस्मिन् एकवचनान्तरूपं? विभक्ति रूपं वदतु। केषु विधये। केषु निचिक्षिपे सचिवेषु टु द मिनिस्टर्स्। उत्तमं। धन्यवादः। अत्र पश्यतु, निचिक्षिपे इति क्रियापदम्। इदानीं पश्यतु अत्र कर्ता का अस्ति? अत्र धूः। So here just to say this is a nijanta form.
So actually what is being handed over is the dhuhu. The bhara of is being handed over. But by him, by whom the king is handing over the bhara to his sachiva. So it is like pathayati, not pathati. Pathayati. So avatarita being a nijanta form of a ava upsarga and tru dhatu. So nijanta form, and that is the reason tena avatarita. Prayojana karta, if you have remembered the nijanta, there are two kartas, prayojaka karta and prayojana karta. The one who is making someone do and the person who is actually doing it. So here, karta being dhuhu, this is being handed over to the sachivesh, to the ministers. But it itself cannot be handed over. So Dilipa is handing over the dhuhu to the ministers. So because of that, the Dilipa is getting Tritiya Vibhakti. I think many of you have completed Kovida and have idea of Nijanta form. Those who haven't, please don't confuse with it. Just note it down. So when you are giving through someone, you are not doing this job by himself, by oneself. So you are getting it done through someone else. It is just like that. So let us see Santanarthaya Vidhaye Swabhujat Avatarita Tena Dhuhu Jagatah Gurvi Sachiveshu Nichikshipe. So Tena Karanena Athva Tasmat Karanat Santanarthaya Kimartham Santanarthaya Bahava Vidhayah Santi तान कर्तुम विधयः ताः कर्तुम स्वभुजात् दिलीपेन जगतः धूहु गुर्वी इत्युक्ते महन्तं भारः धूहु इत्युक्ते महान्तं गुर्वी धूहु सचिवेषु निहितवान् और निचिक्षिपे. Little bit tough words are there, like nichikshipe, and the formation of sentence a little bit off the target. It is not like samanya kartari karmani. It's a mixture of nijanta and the kartari karmani, not karmani but kartari. That is making a little bit difficult. So I'll be taking more time on it. If you have any question, please do ask. This is karmani, no? This is not kartari. It's not. So it is no. It's not a karmani form. It is a nijanta form. Nichikshipe. Okay. Had it been a karmani form, there will be an yakar in the form, like pachyate, gamyate. It's all of a yakar. Yak pratyay will be there, but there is no yak pratyay here. So this is being a nijanta form of avatarita, avatru dhatu. So this dhuhu being handed over. Nichikshipe is a nijanta form of No. Nichikshipe is not the nijanta form. Avatarita is a nijanta form. Avatarita is nijanta, okay. Ha. Tena dhuhu avatarita. Swabhujat jagatah gurvi avatarita. So first sentence ended over there. So in this sentence is the nijanta form usage. There are two karta, basically dhuhu being handed over by Dilipa. If you say in English, dhuhu is being handed over by Dilipa to his ministers. So that is why is the formation of Tritiya. वदतु. गुर्वी इति शब्दस्य मूल गुरु इति शब्द भवितुम् वयम् आगच्छामः. तस्य तस्य स्त्रीलिङ्गत्वं. स्त्रीलिङ्ग. अस्माकं भाषायां वयं वदामः न, गरा है, भारी है, गरी तादृशमेव समानेव अर्थ भासते. मम एव शङ्का न अस्ति. वयं व्याकरणांशान् पश्यामः, परन्तु
हाँ, गुरु इति प्रातिपदिकम् अनन्तरं प्रत्यय, त्रिप्रत्यय. So I wanted first to understand the meaning of the shloka, then we can discuss the Vyakaranamsha. That will be done later on. Like Annapurna Bhagini last time told Valti, if you go on discussing the grammar portion, I will not be coming. So I have been reclusing myself, using the grammar portion too much. इदानीं तु अर्धरात्रि, परन्तु अहम् अत्र एव अस्मि. धन्यवादः भगिनी. मुदितोऽस्मि, महान् सन्तोषः. व्याकरणंशाः समासश्च. सन्तानार्थाय, सन्तानः अर्थः प्रयोजनं यस्य सः सन्तानार्थः इति पदम्. तस्मै इति बहुव्रीहि समास, कारान्त पुल्लिंग चतुर्थी एकवचनम्. सन्तानः अर्थः अथवा प्रयोजनं यस्य सः सन्तानार्थः, सन्तानार्थ इति प्रातिपदिकम्. तस्मै द बहुव्रीहि समास, अकारान्त पुल्लिंग चतुर्थी विभक्ति एकवचन. अस्तु. स्वभुजात् पंचमी एव दृश्यते. स्वस्य भुजः षष्ठी तत्पुरुष आदौ. खुद की बाहों, सबसे पहले तो खुद की बाहों, ओन हैंड्स, देन फ्रॉम द ओन हैंड्स. सो स्वभुजः, स्वस्य भुजः, स्वभुजः, तस्मात्, तो षष्ठी तत्पुरुष, अकारांत पुल्लिंग पंचमी विभक्ति एकवचन. विधये, इकारांत विधि शब्द, पुल्लिंग विधि शब्द, चतुर्थी विभक्ति एकवचनम्. मति शब्दवत्, मतये अपि भवति खलु. विधये. अवतारिता, या I was telling time and again, अव उपसर्गेण सह त्रु इति धातोः ऋजन्त कृत प्रत्ययः. अवतारी इति आदौ धातुः भवति, अनन्तरं कृत प्रत्ययः भवति. So when we are using a nich pratyaya to dhatu, so through dhatu plus nich pratyaya, and we have added ava. So ava plus through plus nich. This is the form when we are using a nich pratyaya. So first nich, ana and chakar will go. Only ikara will stand. So through will become tari. So avatari will be the original dhatu, nijanta dhatu. Now this dhatu will have a different form of 9 lakaras, right? So here avatarita sta pratyanta word prathamam iti. So akaranta stri prathama vibhakti ekvachanam. अत्र तु नामपदम् एव अस्ति, कतः प्रत्ययः अस्ति चेत् नामपदं भवति. जगतः तकारान्त जगत् शब्दः नपुंसकलिंग षष्ठी विभक्ति एकवचनम्. जगत् शब्दवत्. गुर्वी ईकारान्त स्त्री प्रथमा एकवचनम्. अत्र पश्यतु, गुरु इति प्रातिपदिकं प्लस ङिष् प्रत्यय स्ति प्रत्यय, ङिष् प्रत्यय. धूः रेफान्त धुर् इति शब्दः प्रातिपदिकम् इति धुर्, स्त्री प्रथमा विभक्ति एकवचनम्. So original pratipadikam is dhur, then dhuhu is the prathama vibhaktau rupam. Tena dakaranta tad shabda pullinga tritiya ekvachanam. Sachiveshu akaranta sachiva shabdah saptami bahuvachanam. Nichakshipe ni iti dhato adantaram ni iti upasargena saha क्षिप धातोः कर्तरि लिटि आत्मनेपदिनः प्रथम पुरुष एकवचनं रूपम्. सो नि इति उपसर्ग भवति क्षिप धातोः कर्तरि लिट् लकारे आत्मनेपदिना रूपम्. क्षिपति इति तो परस्मैपदी न भवति, परन्तु तस्य आत्मनेपदी रूपाणि अपि भवति. अत्र यदा लिट् लकारे उपसर्ग और इज इट उभयपदी? नहीं, उभयपदी अस्ति. मया द्रष्टव्यं भवति, एक निमिषम्. क्षिप् धातोः क्षिपति इव भवति खलु? उभयपदी अस्ति भगिनी. क्षिप प्रेरणे तुदादिगणस्य धातु उभयपदी अस्ति. ओके, धन्यवाद.
यथा भयन्तः सर्वे जानन्ति यत्र यदा यदा यत्र यत्र लिट् लकार भवति तत्र द्वित्वं भवति. There is a doubling of the first vowel. So when we are saying is a kship dhatu, so how the ksha is formed? By kakara and murdhanya shakara. Like ka and ksha. So here the shakara, first shakara will get deleted. So ka and ksha, kship will be there. Ka plus kship. This is not, if you don't understand, don't try to understand now, please. You will get confused, right? It will, if you have studied the Kovida, you will get it in this Kovida syllabus. Yeah. This is a Dvitam. I'm generally going through the Dvitam. Why you should, as soon as you go through the lit lakar, you should try and understand why it is. Always you find a Dvitam of the first vowel. So, ka and kshipa. And again, it will, Uhoshchu sutrena, it will convert, kakara will convert to chakara. So, chikshipa iti bhavati. And then, when the lit lakara is used, then nichikshipati, nichikshipe iti bhavati. Okay? The samanya dvitva niyam will also hold true in the juhotyadi ganaha lat lakare. Samanya da dhatu asti, dadati iti bhavati. Tatrapi dvitvam bhavati. जुहोत्यादि गणे अपि भवति धा धातु अस्ति दा धातु अस्ति तत्रापि द्वित्वं भवति ददाति दधाति जुहोति तत्रापि द्वित्वं भवति परन्तु लट् लकारे केवलं परन्तु लिट् लकारे सर्वेषु धातुभ्यः भवति सर्वेषु धातुषु भवति अस्तु तर्हि समापयामः कोऽपि शङ्का अस्ति चेत् प्रष्टव्या बहु सम्यक् महोदय धन्यवादः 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 नितिन महोदय धन्यवादः धन्यवादः महोदय